भवे भवेनाज भवे भवस्वमां भवद्भवाय नमः ज्येष्ठाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनाय नमः तेन पवित्रेण वसो सूर्यस्य रश्मिभिः तेभ्यो घोरघोरद्रेभ्यः सर्वेभ्यः सर्वजर्वेभ्यो नमस्ते अस्तु रुद्ररूपे कुन्दस्तनूभिः व्यसेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवः स्वस्ति न पूजा विश्ववेदः स्वस्ति नस्ताक्षरिष्टनेमिः स्वस्ति न बृहस्पतिर्ददातु ॐ शान्तिश्शान्तिश्शान्तिः नमो ब्रह्मणे नमो अस्मग्नये नमो पृथिव्यै नमो ओषधेभ्यः नमो वाचस्पतये नमो विष्णवे शान्तिश्शान्तिश्शान्तिः नमो वाचस्पतये नमो नमो वाचे याचो दिदा याचानुदिदा तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमो ऋषिभ्यो मन्त्रकृभ्यो मन्त्रपतिभ्यो मां ऋषयो मन्त्रकृतो मन्त्रपतयः परादुर्माहं ऋषीन् मन्त्रकृतो मन्त्रपतयो मन्त्रपतीन् पुरादां वैश्वदेवीं मारुपद्यादकं जुवामदस्तां जुष्टां देवेभ्यः शर्म मेद्यौ शर्म पृथिवी शर्म विश्वमिदं जगतो शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापते भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये जजो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणं मे प्रजायै पशूना भूयादुपस्तरणमहं प्रजायै पशूनां भूयादं प्राणापानो मृत्योर्मापादं प्राणापानो मामाहादिष्टमधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुपतिं देवेभ्यो वादमुद्यादमुत्रोयन्यामर्त्येभ्यस्तम्मा देव अवन्दजो भायै पितरोन्मदन्तो ॐ शान्तिश्शान्तिश्शान्तिः शन्नो वादपवदामादरिष्वाजन्नस्तवत सूर्यः अहानिजं भवन्तु नश्च कुमराद्रिप्रतिदीयानां जमुजानोऽभ्युच्चतुजमादित्य उदयतनः जवानश्चन्दमा देव्यो मदन्दृचे चित्स्मह्य प्रतिष्ठस्तभूयाजोऽस्मान् वेति यञ्च वयं विस्मः आवादवाहिवे जदं विवादवाह्यद्रवः त्वगं हि विश्ववेजो देवानां दूतईयते द्वाविमौ वादो वाद आदिन्दोरापरावतः लक्ष्यं मे अन्य आवादपरान्यो वादो यद्रवः यददो वाददे गृहे मृतस्य निद्रेतः ततो नो देहि जीवते ततो नो देहि वेजजम् ततो नो मह आवहवाद आवादवेजजं जम्भूर्मयो भूर्नो हृदे प्रण आयोगं जिदाजितो इन्द्रस्य गृहोऽसि तन्वा प्रपद्येत गुस्ताश्वहसहन्मे अस्य तेन भूप्रपद्ये भूर्भवत्तव प्रपद्ये वायुं प्रपद्येनार्तान् देवतां प्रपद्ये स्मानमाघनं प्रपद्ये प्रजापतिर्ब्रह्मघोषं ब्रह्म प्रपद्य ॐ प्रपद्ये अंतरिक्षम उर्वन्तरं बृहदग्नयः प्रपदाक्षजया वादस्वस्त्या स्वस्तिमान्तयः स्वस्त्या स्वस्तिमानदानि प्राणापानो मृत्योर्मापादं प्राणापानो मामादिष्टं मयि मेधामयि प्रजामयि अग्निस्तेजो ददातु मयि मेधामयि प्रजामयि इन्द्रियं ददातु मयि मेधामयि प्रजामयि चौर्यो ददातु जुभिरक्तभिः परिपादमस्मानिरिष्टेभिस्मिन् सौभगेभिः तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदद्यौः कया नक्षत्रा भवदुदितदावृतस्सखः कया जुजिष्ठयावृत कस्मादित्योमदानां मगुमिष्टो मत्स्यदन्धतः दृढाजिदारु जयपदो अभेजुनस्सखी नाम विदाजरिद्रूणां जदम्भवास्तूलिभिः वयस्सुवर्ण उपदेतुरिन्द्रं वयमेधारुजयो नाथमाना अवध्वान्तमूर्निः पूर्धिचक्षुर्मुमुग्ध्यस्मानधयैव बुद्धान् जन्नो देवीर्भिष्टया आपो बन्धु विदये एजन्योर्भित्रमन्त्रः ईशाना वार्यान्ति परुजपरि एवानो दूर्वे प्रथमसहस्रेण च तेन च काण्डात् प्ररोहन्ति परुजपरि एवानो दूर्वे प्रथमसहस्रेण च तेन च प्ररोहन्ति परुजपरि एवानो ఒకసారి చెప్పండి లక్ష్మి గారు. మృత్యుంజయాజ రుద్రాజ నీలకంఠాజ శంభవే అమృతేశాజ శర్వాజ మహాదేవాజతే నమః. ఓం నమః శివాయ. భువవాపదం సురగణం వందే జగత్కారణం వందే పన్నగభూషణం మృగధరం వందే పశూనాం పతిం వందే సూర్యశశాంకవర్ణినయనం వందే ముకుంద ప్రియం వందే భక్తజనాశ్రయం చ వరదం వందే శివం శంకరం. ఓం అక్షయం బులకాశిలోపలనన్నపూర్ణ భవామి వై అష్టపుష్పినే బృహస్పతి ప్రచోదాస్తానో ముంజన్వగోహసః తపయామి స్థానవోర్జయతు ధాతనామహేరణాయ దక్షాయ సుహవే దునామ్నే స్వాదుర్మిత్రాయ వరుణాయ వాయవే బృహస్పతయే మధుమామదాభ్యః. వీడియో నడుస్తుంది. మంగళం మహదేవ మంగళం పాది
नीराजमन्दरशदामि शुद्ध आजमनेन समर्पयामि दिव्यरक्षाबन्धानः